व्याख्या मुद्रां कर सरसिजैः पुस्तकं शंखचक्रे बिभ्रद्भिन्नस्फटिकरुचिरे पुण्डरीके निषण्णः अम्लानश्रीरमृतविशदैरंशभिः प्लावयन्माम् आविर्भूयाद्धनकमहिमा मानसे वागधीशः। कृष्णाय वासुदेवाय हरये परमात्मने प्रणतक्लेशनाशाय गोविंदाय नमो नमः। संस्कृत शौर्यम् इति आमुखपटले संबद्धाः समेऽपि विद्वांसः समेऽपि जिज्ञासवः छात्राः सहृदयाः सज्जनाः एतस्य संस्कृत शौर्य इति आमुखपटलस्य संस्थापकः प्रबन्धकश्च डॉक्टर राजकुमारः समेषां स्वागतं वर्तते तस्मिन् महाभाष्यव्याख्याने। मान्याः साम्प्रतं महाभाष्यस्य षष्ठाध्यायस्य चतुर्थपादस्य असिद्धवदत्राभात् इति सूत्रविषये विचारः चलति। अद्य वयं ह्रस्वयलोपाल्लोपाश्चायादेशे ल्यपि सिद्धा वक्तव्याः इति वार्तिकम् आदाय यथासमयं भाष्यव्याख्यानं कुर्मः। तत्र तावत् एतदपि यद्वार्तिकं वर्तते तत् एतस्य उपसंख्यानार्थं वर्तते। अत्र ह्रस्व यल्लोप अल्लोपाश्च आयादेशे ल्यपि सिद्धा वक्तव्यः। अर्थात यत् ह्रस्वः जातः यलोपः जातः अल्लोपः जातः तो एते सर्वेपि कार्यविशेषाः अत्र लपि लघुपूर्वात् इति सूत्रेण आयादेशे कर्तव्ये लपि परे सिद्धा भवन्ति असिद्धा न भवन्ति। अर्थात असिद्धवत्राभात् इति सूत्रस्य अपवादस्वरूपम् एतद्वार्तिकं वर्तते। यथा प्रयोगः अत्र दत्तः प्रशमय्यगतः प्रतमय्यगतः प्रवेभिदय्यगतः प्रचिच्छेदय्यगतः प्रस्तनय्यगतः प्रगदय्यगतः। अत्र प्रशमय प्रथमय्य अत्र प्रपूर्वक शम धातु प्रपूर्वक तम धातु अत्र णिच् प्रत्ययः संजातः। णिच् सति अत्र दीर्घा भवति प्रशामयति प्रतामयति इति करणीयमासीत्, किन्तु अत्र एकं सूत्रं वर्तते मितां ह्रस्वः। तत्र मितां ह्रस्व इति ह्रस्वे सति प्रतमयति प्रशमयति इति भवति। तत्र ल्यपि सति प्रशमीय प्रतमीय इत्यवस्थायाम् अत्र ल्यपि परे अत्र लघुपूर्वः अत्र प्रथमिकघटकः इ यः वर्तते। अत्र किं भवति? अत्र ल्यपि लघुपूर्वात् इति सूत्रेण अत्र लघुपूर्वात् परस्य णेः अयादेशः भवति। अत्र णेः अयादेशः अत्रापि जायते, तेन प्रथमय्य प्रशमय्य इति भवति। एवं प्रवेभिदय्य प्रपूर्वक अत्र भिदिर्द्वैधिकरण इति धातुः वर्तते। अत्र अतिशयेन पुनर्वा भिद्यते इति बेभिद्यते। तो बेभिद्यते इति बेभिदय्यते इति एवं तत्र करणीयम्। तत्र एवं अतिशयेन भेदयति पुनर्वा भेदयति इति बेभिद्यते इति एवं रूपेण अत्र बिभेदि य इति अवस्था वर्तते। अत्रापि किं भवति? अत्र वेभिद्य इति वर्तते, क्षम्यतां वेभिद्य इति, तो वेभिद्य ल्यप् अत्र जायते। अत्र
बेभिद्य इत्यवस्थायां तत्र देवदत्तः बेभिद्यते तं यज्ञदत्तः प्रेरयति इति यज्ञदत्तेन देवदत्तः यज्ञदत्तः देवदत्तेन वेभिद्यायति या वैभिद्यायते एवं रूपेण तत्र भवति णिच् भवति। अनन्तरमत्र किं भवति अत्र णिच् परे यकारस्य तत्र यकारस्य यङ् रूपस्य यकारस्य लोपः अपि जायते। तेन आयादेशे सति वेभिद्यय इति भवति एवं प्रच्छेदधातुः प्रचेच्छिद्य इति भवति। एवं तनु विस्तारे धातुः अत्र वर्तते स्तन धातुः क्षम्यतां स्तनु धातुः वर्तते। स्तन धातु स्तन गदी देव शब्दे इति स्तन धातुः गदी धातुः वर्तते। अत्रापि णिच् भवति तेन प्रस्तनय्य प्रगदय्य इति भवति। अत्रापि णित्यस्थाने अय आदेशः भवति। अत्र किं जायते तो प्रशमय्य प्रथमय इत्यत्र तु ह्रस्वकार्यं बेभिदय्य प्रच्छेदय्य अत्र तु यङः यकारस्य लोपः प्रस्तनय्य प्रगदय्य अत्र अल्लोपः अकारस्य लोपः भवति। अत्र एतेषु स्थलेषु तत्र ह्रस्वस्य असिद्धत्वात् अत्र लघुपूर्वत्वं न स्यात्। प्रशमय्य प्रथमय्य इत्यत्र यकारस्य लोपस्य सत्वात् तत्र असिद्धत्वात् तस्य पेभिदय्य इत्यत्रापि तथैव अत्र लघुपूर्वत्वं न स्यात्। एवं प्रस्तनय्य प्रगदय्य इत्यत्रापि बोध्यम्। तेन सर्वत्र अत्र लेपि आयादेशे कर्तव्ये सिद्धाः भवन्ति एते इति वक्तव्यम् इति अत्र उक्तं वर्तते। तेन आयादेशः अत्र भवति। ह्रस्व यलोपाल असिद्धत्वात् लघुरूपात् इति आयादेशः न प्राप्नोति किन्तु यदा एते सिद्धा भवन्ति तदा भवति। अत्र विषयेपि किञ्चित् उच्यते भाष्यकारेण अत्रापि एषः परिहारः समानाश्रयात् सिद्धमिति। अत्र समानाश्रयात् सिद्धं भवति यतोहि समानाश्रयता कार्यं वर्तते अतः अत्र सिद्धं भवति। कथमिति णौ एते विधयः णेर्ल्याप्यायादेशः अर्थात् णी परे एव एते विधयः भवन्ति णेः ल्यपि आयादेशः भवति। एकत्र निमित्तं भवति णी एकत्र उद्देश्यं भवति अतः समानाश्रयता भवति। णिम् आश्रित्येव एतानि कार्याणि भवन्ति इति कृत्वा समानाश्रयत्वात् अत्र सिद्धं भवति। एवमेव भू यूटा भुवं यणोः सिद्धौ वक्तव्यो इति वार्तिकं तु सिद्धान्तकौमुद्यामपि वर्तते। यथा बभूवतुः बभूवुः बुको असिद्धत्वात् उमगादेशः प्राप्नोति स न भवति सिद्धौ वक्तव्यात् एव सिद्धौ वक्तव्य। एवं उपदिदीये उपदिदीयाते अत्र युटः सिद्धत्वात् यणादेशः प्राप्नोति किन्तु तस्य असिद्धत्वम् अत्र न क्रियते सिद्धौ वक्तव्ये इत्युच्यते तेन कार्यं सिद्ध्यति। तो इत्थम् अत्र एतस्य विषये पृथक् वार्तिकम् एतं वर्तते। बुकस्तावन् न वक्तव्यम् अत्र बुक् इति कथनस्य आवश्यकता नास्ति। तर्हि बुकं न वक्ष्यामि एवं वक्ष्यामि भुवो बुङ् लिटो ऊदूदुपधायाः भुवो उगागमस्य लुटो इति न वक्तव्यम्। अभी किं वक्तव्यम् भुवो उदुपधायाः भुवो लुङ् लिङ्गोः ऊत् उपधायाः ऊत् इति कथनीयम्। अर्थात् तत्र भू इत्यत्र उधायाः ऊत् भवति भुवो लिटो ऊदुपधायाः ऊत् इति स्यात्। तो ऊत् इति कृत्य किं भवति यथा अत्र भू धातुः वर्तते अत्र लिट् लकारः तिप् प्रत्ययः तस्य स्थाने ळल् इत्यस्य भू इति भवति। भूङ् लिटो इत्यत्र उगागमः प्राप्नोति किन्तु यदा ऊ इति भवति तत्र ऊ इति जाते भू इत्यस्य उमादेशः स्यात्
ऊवंग तत्र उवंग इति कृते सति अत्र एवं तत्र उवंगः कथं तत्र यतोहि एतत् सूत्रं यद्वर्तते भोगलोटु रुदुब्धायाः तत्र उबधत्वं कथं स्यात् तर्हि भू अ इत्यवस्थायाम् अत्र उवंग भवति अचिष्णु धातु ब्रह्मयोरंगो इति सूत्रेण उवंगि सति अत्र उबधात्वं भूघटके उकारे आगच्छति तेन उत्तम स्यात् तर्हि भूव इति स्वरूपं स्वयमेव सिद्ध्यति न कश्चन दोषः इति कथनस्य आशयः अत्र उङ्गादेशे कृते या उबधा तस्या स्यात् इत्यर्थः भाष्यकारः एतस्य विषये समाधानं प्रस्तौति एवमपि कुतो न खलु एतत् उङ्गादेशे कृते या उबधा तस्याः उत्तमं भविष्यति अत्र एवमपि कुतो न खलु एतत् उङ्गादेशे कृते या उबधा तस्याः एवं अत्र विचारः अत्र तत्र ध्यातव्यः वर्तते पूर्वम् एवं वक्ष्यामि भुवो लुङ् लिटो रुदुपधाया इति अत्र उङ्गादेशे कृते या उबधा तस्याः स्यात् इति तात्पर्यम् अत्र कथितम् अग्रे तावत् प्रत्याक्षेप समाधान भाष्ये अत्र कथयति भाष्यकारः एवमपि कुतो न खलु एतत् उङ्गादेशे कृते या उबधा तस्याः उत्तमं भविष्यति न पुनः साम्प्रतिकी या उबधा तस्याः स्यात् यतोहि या सांप्रतिकी उपधा तस्याः स्यात् चेत् तर्हि भकारस्य स्थाने उत्तमं स्यात् उच्यते नैष दोषः ओरिति वर्तते अत्र ओ इति उच्यते तेन उवर्णस्य भविष्यति ओः इत्युच्यते उवर्णस्य अत्र भविष्यति अर्थात् उवर्णस्य उपधायाः उद्भवति तेवम् आश्रयणात् उवंश कृते उवर्णः उपधा भवति इति न अत्र कार्यं सिद्ध्यति तत् उच्यते भवतु न भवेत् सिद्धं बभूतु बभूव किन्तु इदं न सिद्ध्यति बभूवित् बभूव बभूविथ अत्र न स्यात् किं कारणं गुणवृद्धेः कृतयोः उवर्णाभावात् यदा गुणवृद्धिः स्यात् तर्हि अत्र उवर्णत्वं न स्यात् तदा किं भवति अत्र नात्र गुणवृद्धिः प्राप्नुतः अत्र गुणवृद्धिः तु न भवतः कथं न भवतः किं कारणं किङ्गित् इति प्रतिषेधः किङ्गित् इति प्रतिषेधः भवति प्रश्नः भवति कथम् अत्र कित्वं तु नास्ति भवान् कथं कित्वं वदति उच्यते इन्धि भवति भ्याञ्च इति इन्धि धातु भू धातु अत्र कित्वं भवति तद्वै कित्वं वयं प्रत्याचक्षमहे बुका अत्र बुका अत्र इन्धि भवद्भ्यां यत् कित्वं तस्य प्रत्याख्यानं कुर्मः एतु कित्वेन बुक् प्रत्याख्यायते भवतः यत् कथनं भवति तेन तु कित्वेनैव बुक् प्रत्याख्यायते तर्हि बुका कित्वं प्रत्याख्यायते कित्वेन च बुक् प्रत्याख्यायते तर्हि अत्र करणीयं किम् बुका तत्र कित्वं प्रत्याख्येयम् अथवा कित्वेन बुक् प्रत्याख्येयः किमत्र करणीयं किं कारणं किं न्यायं किं पुनरुक्तम् उच्यते बुग्वचनमेव न्याय्यं बुग्वचनमेव करणीयं सतिः कित्वे स्याताम् एव अत्र गुणवृद्धिः कित्वे सत्यपि गुणवृद्धिः स्याताम् किं कारणम् इग्लक्षणयोः गुणवृद्ध्योः सप्रतिषेधः अत्र प्रतिषेधाय भवति इग्लक्षणयोः गुणवृद्ध्योः प्रतिषेधः न चैषा इग्लक्षणा इग्लक्षणा वृद्धिः एवं तर्हि नार्थो बुका नापि कित्वेन एवं वर्तते चेत् तर्हि कित्वस्य अपि आवश्यकता नास्ति बुकः अपि आवश्यकता नास्ति नार्थो बुका नापि कित्वेन स्ताम् अत्र गुणवृद्धिः अर्थात् गुणवृद्धिः तत्र स्ताम् अर्थात् तत्र भवतः गुणवृद्धिः कथं भवेताम् उच्यते गुणवृद्धेः कृतयोः अभावोश्च कृतयोः या उबधा तस्याः उत्तमं भविष्यति पूर्वं गुणः स्यात् यथा भू इति वर्तते गुणकृते भव इति भवति एवं तत्र भव इति जाते अत्र उबधायाः उत्तमं स्यात् तेन भूव इति स्यात् तेन बुकः यापि आवश्यकता नास्ति अत्र एवमेव कित्वस्यापि आवश्यकता नास्ति गुणवृद्धयोः कृतयोः अभावोश्च कृतयोः या उबधा तस्याः उत्तमं भविष्यति प्रश्नः भवति कथं भविष्यति
ओरिति अवर्णम अपि प्रतिनिर्दिश्यते। ओरिति इत्यत्र अवर्णम अपि निर्दिश्यते, ओ इत्यत्र अवर्णम अपि निर्दिश्यते। यतो भवान् पूर्वम् ओ इति ओ स्थाने उ भवति इति भवान् कथयति। अत्र तु अकारः तत्र कथं स्यात् इति प्रश्नः सञ्जातः। तदा उच्यते ओ इत्यत्र अवर्णमपि प्रतिनिर्दिश्यते। यदा अवर्णं निर्दिश्यते तर्हि इहापि तर्हि प्राप्नोति। कीलालपः पश्य, शुभं यः पश्य, अत्रापि स्यात् पाघटकः अत्र आकारः वर्तते। यते लोपः अत्र बाधकः भविष्यति। अत्र आतो लोप इति सूत्रेण पाघटकस्य आकारस्य यः लोपः भवति, या घटकस्य आकारस्य यः लोपः भवति, सः अत्र बाधकः भविष्यति। अत्र उत्तविधानस्य तदा उच्यते भवतु नाम तत्र दोषः। इह तर्हि प्राप्नोति कीलालपौ कीलालपाः, अर्थात् जसि औ च परे, जसि च परे अत्र प्राप्नुयात्। एवं तर्हि व्यो इति वर्तते, व्योः इति वर्तते। तेन उवर्णं विशेषयिष्यामः। व्योः ओः इति ओः। अत्र व्योः इत्यस्य किं तात्पर्यम्? तत्र अकारोकारयोः आद्गुणे कृते ङस्य ङसोः इति पूर्वोपेकदेश निर्देशात् ओः इति निर्देशः वर्तते। अत्र व्योः इत्यस्य तात्पर्यं वर्तते अत्र यत् अत्र एतद् विषये व्योः इति कथनेन अत्र किं भवति? व्योः अर्थात् ओः इति, ओः इः इति। अत्र इदानीम् ओः इति अनुवर्तते, व्योः इति निवृत्तं भवति, ओः इत्येव गृह्यते, न तु व्योः इति। अत्र एतद् विषये अत्र ओः इत्यत्र अवर्णम् इति भाष्यकारः कथयति। ओः इति अवर्णमपि प्रतिनिर्देशयति पूर्वम् उक्तम् आसीत्। तद्विषये कैयटः कथयति यत् अकारोकारयोः आद्गुणे कृते ङसि ङसोस् इति पूर्वरूपेकादेशः तस्य निर्देशः ओः इति। अर्थात् अश्च उश्च इति ओ या अश्च उश्च इति अनयोः समाहारः ओ। तत्र ङसि ङसोस् इति ङस् परे तत्र ओः इति भवति। तेन ओः इति स्वरूपम् अस्य जायते। व्योः इति कथनस्य किं तात्पर्यम्? व्योः इति प्रकृतं तदेव वर्णक्रमव्यत्ययेन व्योः इति, या वा इति भवति। यकारोपधस्य वकारोपधस्य एवं रूपेण तत्र अकारोकार समुदाय निर्देशे इ इति व्योरित्यनेन विशेषणात् उकारस्यैव यण् भवति, न तु अवर्णस्य इत्येव रूपेण अत्र संसाधितं। भुवोग्लिटो उदुधाय इत्यत्र एवं भूतः एतादृशः प्रयोगः अत्र कृतः वर्तते। अग्रे तावत् भाष्यकारः एतद्विषये विचारयति यत् युटश्चापि न वक्तव्यम्। क्षम्यताम्। अर्थात् बुक् विषये प्रत्याख्यानं तु कथम्? अर्थात् बुक् इत्यस्य सिद्धस्य कथनस्य आवश्यकता नास्ति, तादृशं विवेचनमत्र जातम्। अग्रे उच्यते युटः चापि न वक्तव्यम्। युड् वचन सामर्थ्यात् अत्र तस्य असिद्धत्वं न भविष्यति इति कथनस्य आशयः। अस्त्यन्यत् युड् वचने प्रयोजनं किं? द्वयोः यकारयोः श्रवणं यथा स्यात्, द्वयोः यकारयोः श्रवणं यथा एतदर्थम् अत्र युटः विधानस्य आवश्यकता वर्तते। न व्यञ्जनपरस्य अनेकस्य एकस्य वा यकारश्रवणं प्रति विशेषोऽस्ति। यतो हि व्यञ्जनपरस्य अनेकस्य
एकस्य वा यकारस्य एका एव एकारः भवतु नाम द्वौ वा यकारौ भवताम् तत्र श्रवणे कश्चन विशेषः न भवति तादृशमेव श्रवणं स्यात्। प्रश्नः भवति किं पुनः प्राग्भात् असिद्धम् आहोसित तेन सह असिद्धम् किमत्र करणीयम्। प्राग्भावात् असिद्धं भवति इति भवान् वदति असिद्धवत् प्राभात् इत्यत्र तेन प्राग्भावात् असिद्धं भवति अथवा तेन सह असिद्धं भवति। प्रश्नः भवति अयि भो अयं भूतः सन्देहः कथं समागतः यत् प्राग्भात् सिद्धं असिद्धं भवति आहोसित प्राग्भात् प्राग्भाता सह असिद्धं भवति किम् अत्र भवति किं पुनरत्र सन्देहः उच्यते आंग आंग अयं निर्देशः क्रियते आभाति इति कथनं वर्तते। आंग च पुनः सन्देहं जनयति आंग घृणस्य आवयति आंग इति बहुषु अर्थेषु प्रयुज्यते यथा पाटलिपुत्रात् भ्रष्टो देवः अत्र सन्देहः भवति किं पाटलिपुत्रात् प्राक् भ्रष्टः आहुषित पाटलिपुत्रेण सह भ्रष्टः एवं यापि सन्देहः भवति प्राग्भात् अथवा प्राग्भावेन सह इति सन्देहः भवति। तर्हि पुनः प्रश्नः भवति भवतु नाम तेन सह वा भवतु ततः प्राग् वा भवतु अत्र कः विशेषः उभयत्र उच्यते प्राग्भात् इति चेत् शुना मघोना भूगुणेषूपसंख्यानम् अर्थात प्राग्भात् इति उच्यते तर्हि शूनाम् अघोना भूगुणेषु उपसंख्यानम् शूनः पश्य शूना शूने अत्र श्वन इत्यत्र शोई मुघोना मध्यते इति संप्रसारणं भवति। संप्रसारणे कृते अल्लोपो नः इति सूत्रेण अत्र अनः अकारस्य लोपः प्राप्नोति यस्य पुनः तेन असिद्धत्वम् असिद्धत्वात् तस्य न संयोगात् भवन्तात् इति प्रतिषेधः भविष्यति। एवं अत्र प्राग्भात् इति कथनेन अत्र दोषस्य वर्णनम् अत्र कथितं वर्तते। यस्या प्राग्भात् सिद्धत्वं तस्यापि एष न दोषः प्राग्भात् इति कथनेन यस्य असिद्धत्वं तथा तस्यापि अत्र दोषः न भवति। कथं नास्त्यत्र विशेषः लोपेन निवृत्तौ सत्यां पूर्वत्वेन वा निवृत्तौ अल्लोपेन निवृत्तौ स्याताम् अथवा पूर्वत्वेन वा निवृत्तौ स्याताम् न कश्चन विशेषः विशेषाभावत्र दोषः नास्ति। अयमस्ति विशेषः भाष्यकारः कथयति अल्लोपेन निवृत्तौ सत्याम् उदात्त निवृत्तिस्वरः प्रसज्येते अत्र पूर्वत्वेन वा निवृत्तौ तत्र उदात्त निवृत्तिस्वरः अत्र न प्राप्नुयात्। उदात्त निवृत्तिस्वरः कः भवति एकादेश उदात्तेन उदात्तः इति दत्तं भवति स्वशब्दाकारस्य प्रत्ययस्वरेण अन्तोदात्तता अत्र स्यात्। अग्रे उच्यते तद्विषये नात्रोदात्त निवृत्तिस्वरः प्राप्नोति किं कारणं प्राप्नोति उच्यते न गोष्वन साववर्णः इति सूत्रेण तस्य प्रतिषेधः स्यात्। यतोहि न गोष्वन साववर्ण इति यत् सूत्रं वर्तते तत्सूत्रम् अत्र उदात्त निवृत्तिस्वरम् अत्र तद्विषये एतत् सूत्रं वर्तते। एतत् सूत्रं कथयति यत् गो श्वन साववर्ण आंग अंग आट अंग कृंग कृत एभ्यः प्रागुक्तम न भवति अर्थात एभ्यः पूर्वं यदुक्तम तन्न प्रवर्तते।
इतः पूर्वं किम् उक्तमस्ति यस्य प्रवृत्ति अत्र न भवति इत्यविचारणीयमस्ति। इतः पूर्वं यत् सूत्रमस्ति तत्सूत्रं वर्तते तावत् अत्र एवं तत्र एतत् सूत्रं किं करोति इतः पूर्वं यानि सूत्राणि विभाषा भाषायां जल्लिपोत्तमं षट्त्रिचतुर्भ्यो हलादि ज्ञाश्छन्दस्य बहुलो नाम नितरस्याम रसनुभ्यां मतुप नोंग धातो उदात्त यणो हल पूर्वात् एवं भूतानि सूत्राणि सन्ति। तद् विषये उच्यते गो शब्द विषय श्वन शब्द विषय एवमेव सौ प्रथमैक वचने यह अवर्णान्त भवति तत्र विषये एवं उच्यते एभ्यः प्रागुक्तं न भवति। एवं रूपेण एतत् सूत्रेण तस्य प्रतिषेधः स्यात्। उच्यते नैष उदात्त निवृत्ति स्वरस्य प्रतिषेधः। उदात्त निवृत्ति स्वरस्य प्रतिषेधः न भवति। कस्य तर्हि तृतीय स्वरस्य प्रतिषेधः भवति। सावेकाचस् तृतीयादि विभक्ति इस सूत्रेण विहितः है विहितं यत् कार्यं तद् असिद्धं भवति। तो इदं प्रातिपदिकसिद्धे तृतीया स्वरे लोपे सति उदात्त निवृत्ति स्वर प्रसंगः इति अत्र विशेषः वर्तते। नगोषण इत्यस्य तु निषेधस्य फलं वर्तते श्वभ्यां श्वभि इत्यत्र हलादौ विभक्ति विषये अत्र एतस्य स्वरूपं वर्तते। अग्रे तावत् अत्र प्रयोजनोपास्तं यत्र तर्हि तृतीयादि स्वरः नास्ति तत्र किं स्यात् शुनः पश्य। अत्र श्वन शब्दस्य द्वितीया बहुवचने विषये शुनः पश्यति रूपं तत्र कार्यं कथं व्यवस्था भवितुमर्हति इति प्रश्नः। तद्विषये उच्यते एवं तर्हि न वयं लक्षणस्य प्रतिषेधं शिष्मः। वयं लक्षणस्य प्रतिषेधं न शिष्मः। किं तर्हि येन केनचित् लक्षणेन प्राप्तस्य विभक्ति स्वरस्य अं प्रतिषेधः वक्तव्यः। येन केनापि सूत्रेण लक्षणेनां सूत्रेण प्राप्तस्य विभक्ति स्वरस्य अयं प्रतिषेधं विदधाति। तदा उच्यते यदा एवम् अस्ति तर्हि विभक्ति स्वरः नास्ति बहुशूनि अत्र न स्यात्। तदा उच्यते यदि पुनः अयम् उदात्त निवृत्त स्वरस्य प्रतिषेधः विज्ञायेत तद् नैव शक्यं यः प्रसृजेत् कुमारी इति। एवं तर्हि आचार्य प्रतिज्ञापयति नोदात्त निवृत्ति स्वरः शूनि अवतरति। शूनि विषये उदात्त निवृत्ति स्वरस्य अवतरणमेव न भवति। यदयं स्वर्ण शब्दं गौरादिषु पठति तर्हि किं स्यात् अन्तोदात्तार्थं यत्नं करोति अंतोदात्तम स्यात्। अतत्तु सिद्धम सिद्धम ही स्यात् गीपैव तद् गीपैव अत्र सिद्धम स्यात्। अग्रे तावत् उच्यते मघोनः पश्य मघोना मघोने संप्रसारणे कृते यस्य इति लोपः प्राप्नोति। यस्य इति लोपः प्राप्नोति यस्य पुनः सह तेन असिद्धत्वम् असिद्धता तस्य न भविष्यति। यस्यापि प्राक् भावात् असिद्धत्वं तस्यापि एष दोषः न इति भाष्यकारः प्रतिपादयति। कथं नवदोषः भवति तद् उच्यते भक्षत्येतत् मघवन शब्दः अव्युत्पन्नं प्रातिपदिकम् अस्ति तर्हि अत्र दोषः नास्ति। एवं भूगुणः भूगुणः भूयान् अत्र भूभावे कृते और गुणः इति गुणः प्राप्नोति यस्य पुनः सह तेन असिद्धत्वम् असिद्धता तस्य न भवति। यस्यापि प्राग्भावात् अस्य तस्यापि न एष दोषः कथं दीर्घोच्चारण सामर्थ्यात् तत्र न भवति इति अत्र उच्यते।
अस्ति अन्य दीर्घोच्चारण से प्रयोजनम उच्यते। अथ किमस्ति? भूमा। भूमा इत्यत्र भवति। अत्र निपातनादेत सिद्धम। निपातनम कथम स्यात्? किम निपातनम? बहोर्नय वदुत्तर पद भूमनि इत्यनेन अत्र कार्यं जायते। अर्थात ह्रस्वान्तेपि आदेशे क्रियमाणे भूम इत्यत्र निपातना दीर्घा भवति। तो एवं अग्रे तावत् पुनः भाष्यकारः अत्र चिन्तयति। अथवा पुनरस्तु सह तेन। अत्र भात भाता सह अत्र ग्रहणं भवति। आभात इति चेत् वसु संप्रसारण यलो प्रस्थादीनां प्रतिषेधः। आभात इत्युच्यते तर्हि वसु संप्रसारणं यलोप विधानं प्रस्थादीनाम् आदेश विधानं तत्सर्वम् अत्र सिद्ध्यति इति एवं रीत्या अत्र उच्यते। आभात इति चेत् बहु संप्रसारण यलोप प्रस्थादीनां प्रतिषेधः वक्तव्यः। तेषां प्रतिषेधः कथनीयः। पपुषा पश्तस्वा पश्यनियुषा एतत् सर्वं पूर्वम् आगतम्। संप्रसारणे कृते तस्य असिद्धत्वात् अच इत्यकार लोपादीनि न सिद्ध्यन्ति इति प्रतिपादितवान्। तत्र भाष्यकारः एतद्विषये कथयति। किं कथयति? अत्र सुसंप्रसारणे कृते तस्य सिद्धत्वात् अच इत्यकार लोपादीनि न सिद्ध्यन्ति उच्यते। नैष दोषः। कथम्? उक्तमेतत् समानाश्रयत्वात् सिद्धं। समानतत् सिद्धं भविष्यति। यतो हि बसौ आकार लोपादीनि बस्वद्दस्य विभक्तौ संप्रसारणम् इति भवति। तेन प्रारंभात् अत्र पक्षस्य प्रतिपक्षभावेन उपादीयमानात् अभिविधौ अत्र आकारः बोद्धव्यः, न तु अत्र तेन सहितः अविविधि। तत्र तस्य ग्रहणं कृत्वा पशुषा इत्यादीनां परिहृतानाम् अपि पुनः उपादानम् अस्मिन् पक्षे दोषः प्रागुद्भावितः इति प्रदर्शनार्थम्। अर्थात् दोषाः न सन्ति। यः दोषाः ये च दोषाः तेषां परिहारः पूर्वमेव कृतः वर्तते। अग्रे तत्र यलोप विषय उच्यते। यलोपः सौरी बलाका यः असौ अवर्णः अकारः लुप्यते तस्य असिद्धत्वात् ईशीति ईशीति अत्र सौर्य यसो अवर्णो अकारः लुप्यते तस्य असिद्धत्वात् इति यलोपः न प्राप्नोति। इति परे अत्र यलोपः न प्राप्नोति उच्यते। अत्रापि एषः परिहारः। समानाश्रय वचनात् अत्रापि सिद्धं भविष्यति। कथम्? अत्र समानाश्रयता कथं वर्तते? उच्यते अणि परे अकारलोपस्य प्राप्तिः एवं अणन्तस्य इ इति यलोपः भवति। तर्हि उभयोः साधुत्वं वर्तते। प्रश्नः भवति प्रेस्थादिषु अत्र प्रस्थादीनां प्रतिषेधः वक्तव्यः। प्रस्थादिषु विषयत्र प्रेयान् स्थेयान् प्रस्थादीनाम् असिद्धत्वात् प्रत्येकाचित् प्रकृतिभावः न प्राप्नोति उच्यते। अत्रापि एषः दोषः न भविष्यति। कथमिति? कथं न भविष्यति? उच्यते एवं टिलोप तत्र प्रस्थादीनाम् असिद्धत्वात् प्रकृतिभावः अत्र भवत्येव नहि। तथैव अत्र टिलोपोपि अत्र न भविष्यति इत्येवं रूपेण अत्र प्रतिपादनं कृतम्। तो इत्थम् असिद्धवदत्राभात् इति सूत्रस्य सम्यक्तया व्याख्यानं भगवता भाष्यकारेण तद्व्याख्यात्र कैयटेन तद्व्याख्यात्र नागेशेन च सम्यक्तया विहितम्। एवं रीत्या एतस्य सूत्रस्य अत्र विवेचनं सम्पद्यते। सर्वेभ्यो नमः। जयतु संस्कृतं, जयतु भारतम्।